गणेशपुराणम् क्रीडाखण्ड पञ्चाशत्तमोऽध्यायः गणेशलोकवर्णनम्। मुनिरुवाच कथं च काशीराजेन प्राप्तं तत्स्थानमुत्तमम् मुद्गलस्योपदेशेन तन्मे शंसितुमर्हसि। कवच तीर्थयात्रा प्रसंगेन मुद्गलस्तं नृपं ययो स पूजयित्वा पप्रच्छ सर्वज्ञं तं मुनिं नृपः। नृपवाच विनायकस्य लोकः प्राप्यते स कथं मया। मुनिरुवाच स्वानन्दभुवनेत्येवं निजलोकेति च द्वयम्। वैनायकस्य लोकस्य विख्यातं नाम वर्तते उत्पत्स्यते यदा दैत्यो देवान्तकनरान्तको। विनायकोऽपि तौ हन्तुं मानुषेऽवतरिष्यति स तु बालकरूपेण लीला अद्भुतविक्रमाः करिष्यति नृलोकेऽस्मिन् स्वेच्छाचारी महाबलः। शुक्लस्य भक्तियुक्तस्य दरिद्रस्य गृहे यदा भुक्त्वा दत्त्वा मोघलक्ष्मीं शुक्लायेन्द्रस्य दुर्लभां विवाहार्थं समानीतो दर्शयिष्यति पौरुषम्। यदा ते गृहमागच्छेत् तदा तद्भक्तितो नृप काशीराज महाबाहो निजलोकमवाप्स्यसि। कवच एवमुक्त्वा गते तस्मिन् काशीराजो महामतिः गणेशभक्तिं कुर्वाणः कालाकाङ्क्षी बभूवः। ततो बहुतिथे कालेऽवतीर्णोऽसौ विनायकः कश्यपस्य गृहे यो वै लीलाविग्रहवान् विभुः। हता नानाविधा दैत्याः क्रीडा नानाविधा कृताः दारिद्र्यं हृतवान् सद्यः शुक्लस्यादन् गृहे तदा। काशीराजस्य भवनं पुनरागान् महाबलः। हतो महाबलो दैत्यो देवान्तकनरान्तको स्वानन्दभवनं यातः क्षीरसागरमध्यगम्। काशीराजस्तु विरहात् चिन्तयन् सर्वदा तु तम् आलिङ्गति नरं कञ्चित् अयमेव विनायकः इति मत्वा सभामध्ये सर्वं तादात्मकं जगत् पश्यति स्म दिवारात्रौ सोऽपि तन्मयतामियात् निराहार कदाचित् स तिष्ठति स्म नृपस्तदा। ग्रासमात्रं कदाचित् स भुनक्ति च यथामति कदाचित् धसते क्वापि नृत्यते स्म नृपस्तदा। निद्राते बहुकालं तं पश्यन् स्वप्ने विनायकम्। एवं नृपे स्थिते मात्याश्चिन्तामापो सुदारुणाम्
यदि लोका विजानीयुः पराचक्रं पतित्तदा एवं चिन्तयतां तेषाम् अमात्याणां नृपालये तदैव मोद्गलो ध्यानं विसृज्य नृपतिं यया तद्दर्शनप्राप्तबोधः प्रणनाम नृपमुनिम् उपवेश्यासनपश्चात् सम्पूज्य च यथाविधि बद्धाञ्जलिरुवाचथ धन्यो वंशो जनुर्मम पितरौ मन्दिरं नेत्रे धन्यं त्वद्दर्शनान्मुने यत्प्रसादात् परं स्थानं संसारतारणं नृणाम् अवमानान् महद्दुःखं तं त्वा पुण्येन दृष्टवान् तमोवाच ततो विप्रो वाच तस्य सुतोषितः मुनिरुवाच त्वादृशस्तु विनीतात्मा नैव दृष्टो न च श्रुतः पूजनात् परितुष्टोऽहं वाञ्छितं ते ददाम्यहम् क उवाच तद्वाक्ये परितुष्टोऽसौ काशीराजो जगादतम् अनेनैव च देन स्वानन्दभुवनं मुने इच्छेयं च चिरं तत्र स्थातुं नैव च सम्पदः तत ऊचे मुद्गलोऽसौ परितुष्टस्तया गिरा अनेन जडदेन स्वानन्दभुवनं नृप प्राप्स्यसे त्वं गणेशस्य पुनरावृत्तिवर्जितः भुक्त्वान्न सम्पद 5,000 ब्रह्मकल्पमयं कालं ततः स्वानन्दमाप्स्यसि नृप उवाच कीदृक्सलोक किन्नामा वदः सत्यं मुने मम केन पुण्येन गम्योऽसौ श्रुतालोकमयाखिलाः मुद्गल उवाच शृणु राजन् मया श्रावे महिमा कपिलान्मुनेः सामान्यतः सर्वलोकाः प्रसिद्धा ये श्रुतास्त्वया गहना गतिरत्यन्तम् अस्य लोकस्य भूपते दिव्यलोकेति नामास्य निजलोकेति चापरम् सकामदायिनी पीठे सन्तिष्ठति विनायकः विस्तीर्णं 5,000 योजनानि महामते रत्नकाञ्चन भूमौ स राजते भासयन् दिशः स्वानन्दनामा दिव्योऽयम् इक्षुसागरमध्यगः न वेदैर्न च दानैश्च व्रतयज्ञैर्जपैरपि तपोभिर्विविधैश्च प्राप्यते नैव कर्हि चेत् विनायकस्य कृपया प्राप्यते नित्यभक्तितः समष्टिव्यष्टिरूपोऽत्र सदा तिष्ठति विघ्नराट् पादैः स सप्तपातालं व्याप्य शेषशिरांसि च कूर्मं च कमठं चैव श्रोत्राभ्यां च दिशोऽखिलाः केशैर्व्योमाप्ये संरोध्य स्थित आधार पङ्कजे भ्रूमध्येऽप्यग्निचक्रे तं
त्रेध्याते पुण्यकृत् खेचरे मुद्रया युक्तो नान्यो ध्यातुं न चक्षमः सहस्रपत्रं ब्रह्माण्ड सरोजं विलसत्प्रभम् तत्र तेजस्वरूपोऽस्ति हृदि 12 दशपत्रं नाभिचक्रं लिङ्गे षट्पत्रकं शुभम् षोडशारं कण्ठदेशे तत्र सर्वत्र विघ्नराट् तेजोरूपी दीप्यमानः सत्यलोके यथाविधिः 12 तु वैकुण्ठं तत्र विष्णु सदा स्थितः कण्ठाब्जे पञ्चवक्त्रोऽसौ कैलासे स गणो यथा सोमसूर्याग्निनेत्रोऽसौ भूमण्डलमहोदरः 21 स्वर्गात् स व्याप्य चौषधिरोमवान् सरितसागरायस्य घने बिन्दुर्विभात्य सा ब्रह्माण्डे भान्ति यस्यैव ब्रह्माण्डानि तु रेणुवत् 33 कोटिदेवा जीवा ये च सहस्रशः औदुम्बरगता भान्ति मशका इव तद्गता रचनां तस्य लोकस्य संक्षेपेण ब्रुवेन्नृप तुङ्गं यन्मेरुशिखरं तत्कैलासशिरस्पृहम् सहस्रयोजनं शून्यम् अगम्यं मुनिपुङ्गवैः तत्र एका शक्तिरुच्चैर्भ्रामिका नामतः यत्सम्मता ध्रुवन्त्येव भ्रमरा शुभ्र एव च पद्मासनगतधार शक्तिस्तन्मस्तके स्थिता चामीकरनिभायास्तन्मस्तके कामदायिनी कोटिसूर्यनिभा तस्य मूर्ध्नि पीठं महत्तरम् विकरालं जटाभारं बिभ्रति वदनं तथा सहस्रसूर्यसङ्काश भासयन्ति दिशो दश विस्तीर्णं 10,000 तावदायतम् असङ्ख्यसूर्यसङ्काशं तन्मध्ये योजनायतम् स्वानन्दभवनं भाति यत्र काञ्चन रत्नजाः असङ्ख्याता गृहा भान्ते भास्वरा गजमौक्तिकाः तस्यैव कृपया प्राप्यो दुःखमोहविवर्जितः तदुत्तरे भाति परम् इक्षुसागर एव तु सहस्रपत्रसंयुक्ता तन्मध्ये पद्मिनी शुभा सहस्रपत्रं कमलं तस्यां भाति यथा शशी तत्कर्णिका गतस्तल्पो रत्नकाञ्चन निर्मिताः दिव्याम्बरयुतशेते नृपस्तत्र विनायकः सिद्धिबुद्धि सदा तस्य पादसंवाहनं मुदा कुर्वते परया भक्त्या समवेदस्त्रिमूर्तिमान् गानं करोति शास्त्राणि मूर्तिमन्ते स्तुवन्ति तम् पुराणानि च सर्वाणि वर्णयन्त्यस्य सद्गुणान् बालरूपधरस्तत्र शुण्डादण्ड विराजितः
कोमलाङ्गोरुणनिभो विशालाक्षो विषाणवान् मुकुटे कुण्डलीराजत् कस्तूरीतिलकस्वराट् दिव्यमाल्याम्बरधरो दिव्ये गन्धानुलेपनः मुक्तामणिगणोपेतं सरत्नं दाम सन्धदत् अनन्तकोटिसूर्योजाश्चन्द्रार्धकृतशेखरः स्मरणात् पापः सद्यः स्मृता गङ्गायधानृणाम् तेजोवते ज्वालिनी च शक्तिपर्यङ्कपार्श्वयोः सहस्रादित्यसङ्काशे तिष्ठतो नृप सर्वदा न शीतं न जरात्तत्र क्लमस्वेदोत्ततन्द्र्यपि क्षुधातृषा वा दुःखं वा न कदाचन जायते आनन्दहृदमग्नास्ते तत्रासन्ये सुपुण्यतः विश्वव्यापी बालरूपी यत्र तिष्ठति विश्ववेत् मुद्गल उवाच एवं ते कथितो लोको गणेशस्य यथामति तस्मादनन्यभक्त्या त्वं तमेवाराधय प्रभो क उवाच एवमुक्त्वा गतस्थानं स्वकीयं मुद्गलो मुनिः काशीराजो गणेशस्य भजने तत्परोऽभवत् सहस्रपञ्चवर्षाणि कृत्वा राज्यमनिनः तेन यानमारुह्य गतस्वानन्दधाम तत् तेन यानमारुह्य गतस्वानन्दधाम तत् इति श्रीगणेशपुराणे क्रीडाखण्डे गणेशलोकवर्णनं नाम 50तमोऽध्यायः।